చేసుకో ఇట్లా పూజ నేను వస్తే ఇప్పుడు अनंतासनाय नमः प्रणवत्या परब्रह्मणिः परमात्मा देवता देवी गायत्री छन्दः प्राणायामे विनियोगः ओं भूः ओं भुवः ओं स्वः ओं महः ओं जनः ओं तपः ओं सत्यं ओं सत्यवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् उमापो ज्योतिरसमृतं ब्रह्म भूर्भुवस्वरं शुभावृत्यार्थं च शुभेच्छोभने मङ्गले मुहूर्ते अत्र पृथिव्यायां जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरोः दक्षिणदिग्भागे श्रीशैलस्यात् वायुव्यप्रदेशे श्रीकृष्णावेण्यां गोदावरी और मध्यप्रदेशे सर्वस्वदेवता ब्राह्मण हरिहर गुरुचरणसन्निधौ अस्मिन् वर्तमानेन व्यवहारिकशान्द्रमाणेन स्वस्ति श्री विश्वावसनाम संवत्सरे दक्षिणायने वर्ष ऋतौ भाद्रपदमासे शुक्लपक्षे आध्यायन्तौ षष्ट्याया पादरः वासरस्थौ स्थिरवासरे शुभवासरे शुभनक्षत्रे शुभयोगे शुभकरणे मङ्गलविशेषणविशिष्टायां शुभादितौ श्रीमान् श्रीमतः श्रीरामनामनिशोद्रभवस्य लक्ष्मीनारायणनामदेवस्य सुमतीनाम्नीं नरेन्द्रनामदेवस्य शिरीषानाम्नीं आराध्यनामदेवस्य वर्षितनामदेवस्य सहकुटुम्बानां अस्माकं सह कुटुम्बानां क्षेम स्थैर्य धैर्य विजय अभय आयुः आरोग्य ऐश्वर्य अभिवृद्धि अर्थम धर्म अर्थ काम्य मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं श्री महागणपति पूजा करिष्ये तदंगः कलशाराधनं च करिष्ये ओम తర్వాత మంచి ఒక సాంగ్ డాన్సా డాన్స్ కాకుండా మనం బతుకమ్మ సరే ఒకటి नमः ओम कपिलाय नमः ओम गजकर्णिकाय नमः ओम लंबोदराय नमः ओम विकटाय नमः ओम धूमकेतवे नमः ओम गणाध्यक्षाय नमः ओम चंद्राय नमः नमः ओम वक्रतुंडाय नमः ओम शूर्पकर्णाय नमः ओम कुमार गुरवे नमः ओम सर्वसिद्धिप्रदायकाय नमः ओम मूषिकवाहनाय नमः ओम पार्वतीपुत्राय नमः श्री महागणाधिपतये नमः గ్రీవా పాట పెట్టి మళ్ళా చూడు ఏ ఆగుతుంటే అయిపోతే రోజు కథ వేరు మంచిగుంటే మంచిగుంటాం ఏమంటావు షేరు ఎవరేం చేస్తారో చెయ్యని నాకుంది వేటే నా పని నా పాట గుంజేస్తుంది నీ ఆత్మని ఒక్క లైన్ తోని వినిపిస్తా బాధని